ईश्वरं सच्चिदानन्दं नमामि सर्वदा अहम् अम्बिकायै तु पद्यानि लिखामि अधुना अहम् ज्ञानसरोवरा एषा विदुषी संस्कृतस्य सा यद्यप्यदनं स्वल्पं नास्ति ज्ञाने तु अल्पता पाठिका पाचिका चास्ति गुणदृष्टी तथैव किल संस्कृतभोजन सार्धं सा भोजयति स्वादुचिल प्रतीका तु नम्रताया वाची मधुरता स्थिता अम्बिकायां क्वचित् दृष्टा न मया कापि क्रुद्धता छात्रा गुरुकुलस्यास्ति महाविद्यालयस्य च लोकेन दृश्यते एतत् आशानाशस्य मिश्रणम् फेसबुक महारथी एषा ज्ञानदानं करोति या पोस्टं सुन्दरं कृत्वा वेदवाणीं ददाति सा नद्यां सरसी च भवति तु श्रेष्ठा निर्झरिणी अशुद्धं स्थैर्येण शुचिसलिलमस्थैर्यं तु सदा पाठयति सा किल प्रतिदिनाध्ययनं भवति च नदीवदस्ति सा सदा हि वहति या सा अम्बिका जन्मदिवसः अद्यस्ति एतदर्थं वदाम्यहं यथा हि प्रार्थ्यते मन्त्रे जीवतु शरदशतम्।